श्री कृष्ण श्री कृष्ण उत्तरायणे आयुष्याभिवृद्ध्यर्थमातृभावस्य वीर वेंकटदत्त श्रीनिवास काशी विष्णुदास वेंकटनागभूत्याः युवांशमात्याः वीर वेंकटदत्त श्रीललिता कृष्णदासनामृत्याः सहकुटुम्बस्याः मार्कंडेय आयुष्याभिवृद्धिद्वारा संकल्पयोगिद्वारा जमानस्य मनसंकल्पयोगिद्वारा सिद्धिद्वारा सर्वकार्येषु अनुकूलितासिद्ध्यर्थं मातृसोत्रोद्भवस्य दीक्षितसमावेश्य कुमारीनामस्य जमानसमास्य आदित्यधर्मनामस्य दिव्यकुमारस्य षण्मुखधर्मनामस्य धर्मस्य द्विमातृधर्मोद्भवस्य मातृसोत्रोद्भवस्य दत्तात्रयकृष्णजन्मनामस्य धर्मज्ञः सोत्सलादिनामस्य जमानसमास्य प्रणवकारुण्यनामस्य जमानस्य देवकुमारस्य प्रणयदेवनामस्य धर्मस्य धर्मनामस्य गोत्रोद्भवस्य नामस्य श्रीमान साई श्रीनिवास क्षेमस्थैर्यधैर्यवीर विजयाभयारोग्यैश्वर्याभिवृद्ध्यर्थं संकल्पयोग्यता सिद्धिद्वारा सर्वत्र दिग्विजय सिद्धिद्वारा सर्वकार्येषु अनुकूल्यता संकल्पयोग्यता सिद्धिद्वारा प्राप्ति महाकाली महालक्ष्मी महासरस्वती सर्वात्मदिग्विजय सिद्ध्यर्थं संकल्पयोग्यता सिद्धिद्वारा महाकाली महालक्ष्मी महासरस्वती सकाल नरदृष्ट नरदोष निवारण सिद्धिद्वारा महालक्ष्मी देवता संपूर्ण ग्रहणाक्ष सिद्धिद्वारा सकल नष्टद्रव्य प्राप्ति सिद्धिद्वारा सर्वकार्येषु सकल प्रतिबंधदोष निवारण सिद्ध्यर्थं सर्वप्रतिबंध सिद्धिद्वारा महाकाली महालक्ष्मी महासरस्वती राजस्यामदेवता संपूर्ण ग्रहणाक्ष सिद्धिद्वारा संकल्पयोग्यता श्री महाचंडी देवता ग्रह सिद्ध्यर्थं महानिर्वणि यथाशक्ति खंडीबलाख्यं गरीष्य महागणाधिपति ध्यानं गरीष्य गणपति महामहे ब्रह्मणा ब्रह्मणस्पदानसुरन्वन्मधुरस्वादनं गणपति महाप्रार्थनानमस्कारान् समर्पयामि देवी सरस्वतीवाद्यभिर्वादिनी मदिध्वनाम विक्रीमधुब्रह्मा विष्णु साक्षात् परब्रह्म नमः अस्मत् श्रीगुरुभ्यो नमः हरिः ओम् नमश्चण्डिकायै अस्य श्रीचण्डिकवस्य ब्रह्मा ऋषिः अनुष्ठुप्तः चामुण्डा देवता अङ्गन्यासोत्तरमादरबीजं नवार्णमन्त्रशक्तिः दिग्बन्धदेवतास्त्वं श्रीजगदाम्बा प्रीत्यर्थे श्रीमहाकाली महालक्ष्मी सरस्वती देवता प्रीत्यर्थे आकाङ्गत्वेन पारायणे विनियोगः ओं नमश्चण्डिकायै ओं मार्कण्डेय उवाच यद्गुह्यम्बरमवोच सर्वरक्षाकरं नन्नगस्यदाख्यातं तन्मे विदामः ब्रह्मोवाच अस्ति गुह्यतमं सर्वभूत अपकारकं देव्यास्तकवचं दक्षिण अश्वमहामने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टे कूष्माण्डे चतुर्थकं
पंचमस्कंदमादेति षष्ठंगात्यायिनी सप्तमं कालरात्रि महागौरी ज्याष्ठमं नवमं सिद्धिदात्री नवदुर्गात्मकीर्तिदाः उक्ताज्ञेता नामानि ब्रह्मणे महात्मना अग्निराधह्यमानस्तु शत्रुमध्ये गतवर्णे विषमे दुर्गमे जीवाभयात्मा शरणं गताः न तेषां जायते किञ्चित् अशुभप्रणसङ्गणे नापदन्तस्य वस्यामि शोकदुःखभयन्नहि यैस्तभक्त्या स्मृतानूनां तेषां बुद्धिप्रजायते ये त्वां स्मरन्ति देवैः रक्षते तान् संशयः प्रयततमुस्थादु चामुण्डावाराहि महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिशुवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मे हंससमारूढा सर्वाभरणभूषिता इत्येतावादरः सर्वयोगसमन्विताः नानाभरणसौभाग्या नानारत्नभूषोभिताः निश्चयन्तिरसमारूढा देव्यक्रसमाकुलाः शङ्खं चक्रं गदा शक्तिफलं प्रसरायुधं खेटबन्धोमरद्देवदृशङ्पासमेव च कुन्तायुधं त्रिशूलज्ञसारङ्गमायुधमुत्तमं दैत्यानन्देहमासाय भक्तानोभयाय च धारयन्त्यायुधानि त्वं देवानां च हिताय वै नमस्ते महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशने राहिमां देवदुष्प्रेक्ष शत्रूणां भयवर्धिने राज्यां रक्षोदमामेन्द्रियाग्नेयमग्निदेवता दक्षिणेवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्चां वारिणी रक्षद्वायुव्यां मृगवाहिनी प्रतीच्चां पादकौमारी ईशान्यां ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माण्डमे रक्षदस्तात् वैष्णवीता देवं दशदेव रक्ष चामुण्डा शर्वाहना जया मे चाकृपादविजया पादपृष्ठतः ऐदावामपार्श्वे दक्षिणपदायिताः शिखामुज्योतिनि रक्षदमामुद्धिव्यवस्थिता मालाधरे ललाडे च भ्रो रक्षत् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुरोर्मध्ये श्रोत्रयोत्कारवासिनी कपोलोगालिका रक्षत् कर्णमूले दिशाङ्करी नासिकायां सुगन्धा उत्तरोष्ठेर्चिका अधिरेचामृतकरा जिह्वायां च सरस्वती दन्तां रक्षतकौमारी कण्ठदेशचण्डिका घण्टिकां चित्रघण्टा च महामाया स्वालके कामाक्षिजुलक्षद्वाचं मे श्रमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशधनुद्धरी नीलग्रीवाबहिः नलिकां लघुपरि स्कन्दयोर्गर्जनि रक्षत् बाहुमे वज्रधारिणी हस्तयोर्दण्डिन रक्षदम्बिका काङ्गुलिष्ठा मखाञ्जूलेश्वरी रक्षत् कुक्षो रक्षत् कुलेश्वरी स्तनो रक्षन्महादेवी मनस्व गुरासिनी हृदये ललिता देवी गोतरेश्वरधारिणी नाभोचगामिनी रक्षत् गुह्यं गुह्येश्वरी धा गोतराकामिकामे खङ्गुदे महिषवाहिनी काट्यां भगवती रक्षत् जाह्नवी विद्यावासिनी जंगे महाबला रक्षत् सर्वगा उपदायिनी गुल्भयोर्नार्सिंहेत पादपृष्ठे तैसी पादाङ्गुलीश्वरी रक्षत् पादः स्थलवासिनी नखादंष्टाकरी केशांश्चैर्वध्वकेसनी रोमगुर्भेश गोभेरे त्वचं वागीश्वरीधा रक्तमज्जावसामासन्यस्थमेधांसि पार्वती मन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मभूषे कभयचूडामणिसुधा ज्वालामुखी नवज्वालामभेजा समसन्धिषु शुक्रं ब्रह्माण्डमे रक्षच्छायां चत्रेश्वरीधा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानो तथा व्यानं दानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजसमश्चैव रक्षन्नारायणीर्दा आयु रक्षत वाराही धर्मं रक्षत वैष्णवी यजकीर्तिलक्ष्मी च धनं नित्यां च दक्षिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रान् रक्षेन्महालक्ष्मी भार्यां रक्षत भैरवी बन्धानादपदान् रक्षेन्मार्गं क्षेमकरीधा राजद्वारे महालक्ष्मी विजया सर्वतः स्थिता रक्षाहीनं ते स्थानं गच्छतं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेत् यच्छेत् भवात्मनः कवचेनावृता नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्धलाभश्चाविजयः सर्वकामिकः यं यं चिन्तयते कामं तं प्राप्नोति मुत्सितं परमैश्वर्यमतुलं प्राप्स्यते पुत्रे पुमान् गर्भयोजायते मध्ये सङ्ग्रामे शोभरायुताः त्रैलोक्यद्भवेत् पूजः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामृतदुर्लभि यत्प्रयतो नित्यं त्रिसन्ध्यं त्रिद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये शोभरायुताः जीवेद्वर्षस्य साग्रम् अनोपमृत्युवर्जितः नस्यन्ति व्याधयः सर्वे लोताः स्फोटकादयः स्थावरञ्जङ्गमन्त्येव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराख्यतराश्चैव जलजाश्चोपदेशकाः सहजाकुलजा मालाः शाकिनी ढाकिनी दधा अन्तरिक्षाजराघोर ढाकिनीश्च महाबला ग्रहभूतविजाश्च यक्षर्धर्वराक्षसाः ग्रह ब्रह्मराक्षसवेदाः कूष्माण्डभैरवादयः मत्स्यन्दर्शनात् तस्य कवच हृदयमस्थिते मानो न तु भवेद्राज्ञस्तेजोद्धिकरम्बरं यत्सावद्धेवीर्यपण्डितभूतले जपे सप्तदे गुरुत्वादगौरम्बरा यावत् भूमण्डलं तावत् तिष्ठति मेदिन्यां सम्प्रति प्रपौत्रिकी
देहं देवरमस्थानं सैरभुतुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादं लभते परमं रूपं शिवेन समोदे ॐ हे श्रीवराहं हरिब्रह्महिरायते दिव्या कवचम् अस्य श्रीमद्गर्जनास्तोत्रमन्त्रस्य विष्णुऋषिः अनुष्ठुप्तः श्रीमहालक्ष्मी देवता जगदाम्बा प्रीत्यर्थे सप्तशदेवाणाङ्ग विनियोगः ओं नमश्चण्डिकायै मार्कण्डेय उवाच ओं जयन्ती मङ्गलकाली भद्रकाली कपालिनी दुर्गा क्षमा सुभाधात्री स्वाहा स्वधा नमोऽस्तुते जय त्वं चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्ते मधुकैटभवद्दे विद्राविधात्मभगते नमः रूपं देहि जयं देहि यशो देहि द्विजो जहि महिषासुरनिर्नासि भक्तानां सुगते नमः रूपं देहि जयं देहि यशो देहि द्विजो जहि ओं भक्तविजवदे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विजो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनि रूपं देहि जयं देहि यशो देहि द्विजो जहि गन्धिताङ्गिरिदेवी सर्वतोभयदायिनी रूपं देहि जयं देहि यशो देहि द्विजो जहि अचिन्त्यरूपजनित सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विजो जहि नदेभ्यः सर्वदा भक्त्या चण्डिका गिरिजामहे रूपं देहि जयं देहि यशो देहि द्विजो जहि स्तवद्भ्यो भक्तपूर्वां त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विजो जहि चण्डिकेशत्वामर्चयन्ति यः भक्तिदः रूपं देहि जयं देहि यशो देहि द्विजो जहि देहसौभाग्यमारोग्यं देहि मे ब्रह्मसुखं रूपं देहि जयं देहि यशो देहि द्विजो जहि विदेहि द्विजनासां विदेहि बलमुक्षकैः रूपं देहि जयं देहि यशो देहि द्विजो जहि विदेहि देहि कल्याणं विदेहि परमाश्रयं रूपं देहि जयं देहि यशो देहि द्विजो जहि सुरासुरसुररत्नानिगुरुश्च चरणे रूपं देहि जयं देहि यशो देहि द्विजो जहि विद्यावंदय सस्वंद लक्ष्मणंजन गुरु रूपं देहि जयं देहि यशो देहि द्विजो जहि प्रचंडो दैत्य सर्पज्ञ चंडिके प्रदायमि रूपं देहि जयं देहि यशो देहि द्विजो जहि चतुर्भुजे तथोस्ते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विजो जहि कृष्णसंस्कृते देवी सस्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विजो जहि हिमाचलसुधानाथसंस्थे परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विजो जहि इंद्राणि पदसद्भावा भूयिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विजो जहि देव प्रचंड दोर्दंड दैत्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि द्विजो जहि देवे भक्तजनोद्दाम दत्तानंदमे दयंबिके रूपं देहि जयं देहि यशो देहि द्विजो जहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं कारणीं दुर्गतसागर शिवलोद्भवाम् इदं स्तोत्रं पठित्वा महास्तोत्रं पठन्नरः सप्तसप्तशती संक्षपरमात्मसम्पदां ओं देवी महात्मे नमस्य श्रीकरकमन्त्रस्यासो ऋषिः अनुष्ठितः श्रीमहासरस्वती देवता जगदाम्बा प्रीत्यर्थसप्तदेवाडाहङ्ग नारायणे विनियोगः ओं नमश्चण्डिकायै मार्कण्डेय उवाच विशुद्धज्ञानदेहाय दिव्ये दिव्येक्षे श्रेयप्राप्तिनिमित्ताय नमस्वमार्थधारिणे सर्वमेतद्विजानीय मन्त्राणमभिजयकं स्वभिक्षमो वाप्नोतं जाप्यतत्परः सिद्ध्यान्त्युच्चारणादीनि वस्तूनि सकलान्यपि ये तेन स्तवतान् देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं न किञ्चित् विद्यते विना जात्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकसङ्कममाहरः कृत्वा न मन्त्रयामास सर्वमेव वेदं शुभम् स्तोत्रं वैचण्डिकायासु दक्षगुप्तं जगारसः स्वामाप्तिर्नजबन्यस्यातां यथा वह्निहन्त्रिणां स्वभिक्षमो वाप्नोति सर्वमेव वह्नाय संशयः कृष्णायां वाच तस्य नष्टं यां समाहितः ददातिप्रतिगृह्णाति नान्यदहिषा प्रसयति उत्तररूपेण कीलेन महादेवेन कीलं योनिष्कीलविधायेन अत्यञ्जभयं स्फुटो ससिद्धगणस्य गन्धर्वो जाप्यते नरः न चैव्याप्यपणस्य भयं वा विहजायते नाममृत्यो संयाति मृतमोक्षमाप्नुयात् ज्ञात्वा प्रारभ्य कुरुते तनकुर्वाण विनश्यति ततो ज्ञात्वा सम्पन्नमिदं प्रारभ्यते पदैः सौभाग्याय यत्किञ्चित् दृश्यते लग्नाजने तत्सर्वं त्वत्प्रसादेन तेन जाप्यमिदं सुखं कन्ये स्वयप्यमानेऽस्मिन् स्तोत्रे सम्पदृच्छकैः भावाद्येव समग्रावितः प्रारभ्यमेव वदतु ऐश्वर्ययत्प्रसादेन स्वभावज्ञारोग्यसम्पदः सद्ग्रहानुप्रमोक्षस्तूयते सहनकिञ्जनैः ॐ देवमहात्मये कीलकः ओं रात्रिद्याज्यष्टरुक्तस्याकुसगतोभरो रात्रिर्वा भारद्वाजो ऋषिः रात्रिर्देवता गायत्री छन्दः देवमहात्मवाणे योगः ओं नमश्चण्डिकायै ओं रात्रिव्यक्षदा इति वृत्तादेव्यक्षभिः विश्वाधिश्रियोधिता
पूर्वप्रमत्यनुगतो देव्युद्वदः योषाभाय नमः निरुस्वसारमस्कृतोषितं देव्या यदि अवेदास्ते नमः सानो अद्यस्या वयन्नितयामन्न विक्ष्महे वृक्षैर्वस्दम्बयः विक्रामासभिक्षतपत्वं दर्वक्षिणः निस्त्येनस्तदर्दनः यावया वृक्षमर्कं यावयस्ते नमोऽग्ने तथा नस्धरा भव उमावेदत्तमकृष्णव्यक्तमस्ता कृष्णेव यातया उपदेगायवागरं नैषधे दिद्वः रात्रिस्त्वपत्नयुज्यसे योगः प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः शाकम्भरी रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकालीप्रीत्यर्थे प्रथमचरित्रपारायणे विनियोगः ध्यानं खड्गञ्चक्रगदेशोपरिहांसोलं भुषुण्डींसिरः सङ्गं सन्दहतिं करैस्त्रनयनं कृपाङ्गभूषावृतां नीलास्मद्युतिमास्य पादस्यकां सेवे महाकालिकां रामस्तौ सुकृते हरोगमरजोऽहं कुम्भभृङ्गैडभम् ओम ऐं ओम नमश्चण्डिकायै ओम ऐं मार्कण्डेय उवाच सावर्णसूर्यतनयोजोमनः निशामेतोत्पत्तिस्तराद्गतो मम महामायानुभावेन धामन् वक्राधिपः स्वबभूव महाभागसावर्णस्तनयोरवेः स्वारोषेन्द्रे पूर्वचैत्रवंशसमुद्भवः सुरभो नाम राजा भूसमस्ते क्षितिमण्डले तस्य बालय तत्सम्यक् प्रजाः पुत्रानुववर्षान् बभूव शत्रवो भूपाकोलाविध्वंसभिर्जितः गोलाभ्यन्तरस्था तस्य धैर्यभवत्यर्थप्रबलदण्डिनः न्यूनैरपस्थैर्युद्धे गोलाभ्यन्तभिर्जितः ततः स्वप्रमायातो निजदेशाधिपो भवतु आक्रान्तसमहाभागस्तैस्तदा प्रबलार्भिः अमात्यैर्वरिभिर्दुष्टैर्परसिद्धरात्मैः कोशाबलं चापहृतन्त्रं स्वप्रेततः तदा मृगया व्याज्यनहृतस्वाम्यसभूपतिः एकाक्यः मानुष्य जगामगहनं वनं सदात्रासनमद्राक्षिद्विजवर्यसमेततः प्रशान्तस्वाब्लाकिरणमुनिशिष्योऽभिजोभिदो तस्थो गञ्जत्सकालं जमजनाथेन सत्कृतः यतश्चेतश्चवितरं तत्मन्मनुविराश्रमे कवचिद्यत्तदादत्रमौत्वा कृष्णयत्नः मत्पूर्वै पालकं पूर्वं मया हीनं पुरोहितत् मद्भृत्यैतैरविद्युत्यै दुर्मदा काल्यते नमः न जाने सप्रधानमैश्वरहस्तिस्तावतः मम वैर्वशं यातः कान्भोगानुप्लुप्स्यते हेममानगतानि चम्रसाधनभोजैः अनुवृत्तिं ध्रुवन्त्ये जग्रवन्त्यमहि भृताम् असम्यग्वैर्स्तैकुर्वद्भिः सहितं सञ्चतस्य दुःखेन क्षयङ्गोगमिष्यति एतच्छान्यत्तदेकं चिन्तयामासपार्थिवः तत्र प्राश्रमाभ्यासवैश्यमयचन्द्रदर्शितः सपृष्टस्तेन कस्त्वं भवेतश्चागमनेत्रगः स्वसहजैव अस्मात् बन्धुर्मन एव लक्ष्यते इत्यागतं यस्य भूपते प्रणयोतं प्रत्युवाच सतं वैश्यः प्रश्रया वनुतानृपं वैश्योवाच समाधिर्नाम वैश्यः हत्वन्वधनिनाङ्गुले पुत्रदारेण्यरस्य धनलो वासादिभिः विहेनश्चधनेधारे पुत्रैरादाय मे धनं वनमभ्यागतो दुःखे निरस्तश्चाप्तबन्धिभिः सोऽहं न वेदं मित्राणां कुशलाकुशलात्मिकां प्रवृत्ति स्वजनानां जदानानां जातृसंस्थितः किन्नि तेषां गृहे क्षमक्षेमं किन्नु साम्प्रतं कथन्ते किन्नु संवृत्ताः दुर्वृत्ताः किन्नु मे सुताः राजोवाच येर्निरस्तभवावृत्ते पुत्रदारादिभिर्दिनैः येषुगम्भव तस्मेऽहं नमद्भातिमानसं वैश्योवाच एवमेतद्यदाप्राह भवानस्मद्गतं वचः किं करो मत्नाति मम निष्ठुरतां मनः यैः सन्त्यद्यपि दुरस्नेहं पति स्वजनः जहाद्यदेश्वरवे मनः किमे तन्नाभिजानामि जानन् मद्महामते यत्प्रेमप्रवणञ्जित्रगणेष्वन्धुषु तेषां कृते मे निःश्वासोदोर्मनस्किञ्चयायते करोमि किं यन्नमनस्त्वेषु प्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितो विप्रातोम्बनसमुपस्थितो समाधिर्नाम वैश्यो दौतजवाध्यवसत्तमः कृत्वा युते धान्या यदार्हं तेन संविदम् उपविष्टोगदाकाश्चिच्चक्रवैश्यवार्धिवो राजोवाच भगवन् स्वामहं द्रष्टुमिच्छामि एकमतस्वदतु दुःखायन्मे मनसा स्वचिन्तयद्वां विना मम त्वङ्गद्राज्यस्य राज्याङ्गेष्वखिलेष्वपि जानदपि राज्ञश्च किमेतं मनुसत्तमा अयं जनकपुच्चैधारयवृच्चैः स्वोद्यतः स्वजनेन सञ्चक्तस्तेषाद्धिदाप्यति एवमेषं तदाहं जत्वावत्यन्ति दुःखितो दृष्टदोषो विषये मम त्वा कृष्णमानसो यत्किमेतं महाभागयन्मोहज्ञानोरपि ममास्येत भवत्येष विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्य तमस्य जन्तो विषयगोचरे विशेष महाभागयाति एवं पृथक् पृथक् दिवान्धः प्राणिनः केचित् रात्रावन्धस्तावरे केचित् दिवातधारात्रो प्राणस्त्रियदृष्टयः
ज्ञाननामनया सत्यं चिन्तितेन हि केवलं यतो हि ज्ञानं सर्ववसुवक्षुमृगादयः ज्ञानं जतन्मनुष्याणां वित्तेषां मृगपक्षिणां मनुष्याणां जत्तेषां तुल्यमन्यतदोभयोः ज्ञाने वदतमस्य कर्मदङ्गा जावजञ्जुषो क्षणमोक्षादृतात्मः विद्यमानभिक्षुतः मानुषामनुजव्याग्रासाभिलाषदतान् प्रति लोभात् प्रत्यवगाराय नन्यतान् नपश्यति तथा मम तावत्यमोहयत्निर्बाधिताः महामायाप्रभावेण संसारस्थितिकारिण तन्नात्रस्मय कार्ययोगनिद्रा जगत्पतेः महामायाः रष्टया सम्मोह्यते चेतु ज्ञानिनामपि चेतां श्रीदेवी भगवती हि सा बलादाकृक्षमोहाया महामाया प्रयच्छति तया विसृज्यते विश्वजगते तच्चराचरं सैषा प्रसन्नवदा नृणां भवति मुक्तये सा विद्याप्रमुक्ते हेतुभूत अधुनातने संसारबन्धहेतुस्तथैव सर्वेश्वरेश्वरी राजोवाच भगवान् का हि सा देवी महामायेति भवान् ब्रवीति कथमुक्तं नासा कर्मास्याच्च किन्द्विजा यत्प्रभवत सा देवी यत्स्वरूपैदुद्भवा तत्सर्वद्रोदृच्छामि कृत्वा ब्रह्मविदाम्बरा ऋषिरुवाच नित्यैव सा जगन्मूर्ति सर्वसन्ततं तथा मम तावर्त्यमोहगत्यरिबाधां तथा उत्पत्तिर्बहुधा सुहृदा मम देवानाङ्गारि नित्यतमाविर्भव सा यदा उत्पन्ने तदालोच्य नित्याभ्यभिधीयते योगनिद्रा यदा विष्णुर्जगत्ये कारणविकृते आस्तीर्यते भगवान् प्रभुः यदा द्वावसरोघोरविख्यातमधिकैडभो विष्णुकर्णमलोद्भूतोऽहं तं ब्रह्मणामुच्यतो सनाभिगमले विष्णोस्तुतो ब्रह्मा प्रियापतिः दृष्ट्वा तवद्राजोग्रवृतजनार्दनो दृष्टाव्योगनिद्रातामेकागृहृदये स्थिताः अवबोधनार्थाय हरेहर्ण्यतृकालीं ईश्वरेश्वरीं जगद्धात्रीं संहारकारिणीं निद्रां भगवतीं विष्णुदत्तां सप्रभु ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं षट्कारस्वरात्मिका सुधात्मक्षरेण अध्यमात्रात्मिका ग्रहात्मात्रात्मिका सदा अर्थमात्रा सदा नित्ययानुच्छार विजयतः त्वमेव सन्ध्यावित्रे त्वं देव जन्नीपरा वयदध्यार्यते विश्वमये जगत् वयदत्पाल्यते देवी त्वमस्सन्ते सर्वदा दृष्टदृष्टोपात्वास्तिद्रुपारिपालने तयः मधुद्रुपा देवदोस्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेव महादरि प्रगतेश्वर च सर्वस्यावणत्रयभावनि कालरात्रि महारात्रि मोहरात्रिष्टधारिण त्वं श्री त्वं श्री त्वं हरे त्वं बुद्धिर्मदलक्षणा लज्जापुष्टश्री त्वं दीक्षाद्रेव च खड्गिनेषु घोरगदिनी चित्रिणिधा शङ्करेजा निबाणपुष्टिमृगायुधा सौम्या सौम्यतराज सौम्येभ्य स्वसुन्दरी परापराण त्वमेव परमेश्वरी इच्छा किंचित् क्वचित्वस्तु सहसद्भागिलात्मके तस्य सर्वस्य या शक्ति सात्वं किं स्तूयते यदा यया त्वया जगत्सरष्टात्यत्पात्यत्या जगत् स्वनिद्राय साम्यतः कस्त्वां स्वद्भिहेश्वरः विष्णुशरीरग्रहणमहमेशारेव च कार्दास्ते दोतस्त्वाङ्कस्तोऽग्निशक्तिमान् भवेत् सात्वमित्थं प्रभावै स्वैरुदादय देवदंस्तुदा मोहयेदोदराधर्षभद्रो मतिकैडभो प्रभोदञ्च गत्स्वामनीतामच्युतोरघु बोधश्चक्रितामस्याहन्तमे ब्रह्मादरो ऋषिरुवाच एवस्दादेवतामसत्रवेश कृष्णप्रबोधनार्दाय निहन्तं अधिकैडभो नात्र सेवसगावः हृदयभ्यस्तदारसाः निर्गमेदसनेदस्थ ब्रह्मणो यत्तजन्मनः मुक्तस्थौ च गन्नाथास्तयामुत्तजनार्दनः एकार्णवेः सैनादो मधुकैडबोधरात्मनपतिभिपराक्रमो क्रोधरक्तक्षणावत्तं ब्रह्माण्डजनितोद्यमो समुत्थायितस्ताभ्यविदय भगवानहरिः पञ्चवर्षसहस्राणबाहुः प्रहरणोभोः तावप्यतिबलोन्मत्तो महामाया विमोहितो दत्तवन्दोरस्मकौरीतामिषुकेशवं श्रीभगवानुवाच भवेतामद्यमेतुष्टमोवद्योभाविकी किमन्येन वरेण्यात्र एतावृद्धवतं मम ऋषिरुवाच ॐ वञ्चिताभ्यामेतदा सर्वमपयमयञ्जयतु विलोक्यदाभ्यागेत कमले कमलेक्षणं भगवान् कमलेक्षणः अवाञ्जहिनि यत्रोर्विसलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगधा प्रदा कृत्वा चक्रेण वैच्छिन्य जगरे सरसेतयोः एवमेष उत्पन्न ब्रह्मणा संस्था स्वयं प्रभावस्य देव्या सुभूय शृण्वतां ते ऐ ॐ जय श्री मार्कण्डेयपुराणे देवी महात्म्ये प्रथमः मध्यमचरित्रस्य कृष्ण ऋषि महालक्ष्मी देवता कृष्णछन्दः शाकंभरी शक्ति दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं महालक्ष्मी प्रीत्यर्थे मध्यमचरित्र नारायणे विनियोगः ध्यानम् ओम अक्षत्रुत् परसंगदे सकुलशं पद्मधनुष्कुण्डिकां दण्डं सिक्तिवसञ्जर्म जलजां खण्डासुराभाजनं स्थूलं पाशसुदर्शने तददितिं हस्ते प्रसन्नाननां सेवे सैरभिवर्धिनीं महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिर्वाच
देवासर्वभवद्युद्धपूर्णमब्दुतम्बरा महेशधुराणमधिपे देवानाट्यप्रान्तरे अत्राजरे महावीर्यदैवसंयम्रायुधो जित्वा सकलानिन्द्र देवानिन्द्र भून्महिषासुरः तत्र तदा प्रायुधादेव अग्नयनुमृजापतिं पुरस्कृत्यगदास्तत्रेत्र गरुडध्वजो यथा वृत्तन्द्रवन्दे यथा वृत्तन्दयतस्मन् महिषासुरदेशं रेसा कथयामास देवा भविस्त्रं सूर्येन्द्रियाग्निलेन्द्र यमस्य वरुणस्य अन्यजात्याधिकारं तस्मैमेव हरिष्यति सर्गान्नाकृता सर्वैतेन देवगणा भुवि वितरन्त्यधामच्च महेशनुद्रात्मा एतद्वगैदं सर्वममरार्विचेषितं शरणं वः प्रपन्नास्मृधस्तस्य वचन्त्यताम् उत्थान समय देवानामचास मधुसूदनः चकार गोमजम्भुचपुरुगडे गुल्लार्नो यदोदिको पूर्णस्य चक्रणवदनात्ततः निश्चक्रं हत्तेज ब्रह्मणः शङ्करस्य च अन्येषाञ्चैव देवानां शक्रादिरंसरेरतः निर्गतवर्षं हत्तेज सत्यैक्यं समगच्छत अदेवदे चक्कुडन्वलन्दरूपरोधो दरुसहस्रास्तत्र ज्वालाव्याप्तिदिगन्धरम् अदुलन्दत्र तेज सर्वदेवसरेरद्वयम् एकस्तदपूर्णारिव्याप्तिरगत्रियं द्विषा यदभूचा मोहन्दे स्तेनाजायुतन्मह याम्यांजाभवन्के सबाहो विष्णुदेशा सौम्यानतनयोरिद्मद्रेन्द्रमद्यञ्जेन्द्रनजाभवद् वारुणेन जङ्घो निजम्बस्तेसा भव ब्रह्मणसे सभवदोपतङ्गुल्योक्कदेशा वसूनाञ्जकराङ्गुल्य कौबेरनिजनादिग अस्यां संस्था सम्भूता प्राजावृत्तेन देशा नयनत्रतयं जज्ञे तथा बहुदेशा भ्रुवो सन्ध्यस्तेजः श्रवणावनलस्य च अन्येषां चैव देवानां सम्भवस्तेषान्दिवा ततः समस्तदेवानां तेजरसमुद्भवा आम्लोत्तमं प्रापुरमहिषात्थितः आं सोलं सोलाद्विनिष्कृष्टस्य पुनागतिरुगु चक्रं च दत्तवान् कृष्णसमुत्पाच्य चक्रतः शङ्खं च वर्णस्य तिन्दस्य दत्तासनः मार्गो दत्तवान् शाबम्बाणमुनिर्दिशति वज्रमेन्द्रसमुत्पाच्य कुलशादमराधिपाः ददोदस्य सहस्राक्षघण्टामयिरावताद्यजात् कालदण्डाब्जमोदण्डं वासं चाम्बुदो प्रयापतिश्चाक्षमालं ददो ब्रह्मकमण्डलो नमस्तरोम गुबेश नजरस्मिन्दवाग्रह कालश्चदत्तवान् खड्गं दस्याजन्मतिर्मलं क्षीरोदशामराहारमजरे चतुधाम्बरे चूडामणिं दधा दिव्यं कुण्डले खड्गानि च अर्धचन्द्रं ददा शुभ्रं केयूरां दहवाहुषु नूपुरवयं रौदत्वक्किरैवे एकमनमुत्तमम् अंगुलेकरत्नानि समस्तस्वङ्गुलीश्च विश्वकर्मा ददौतस्य परसञ्जातनिर्मलम् अस्त्राञ्जने ग्रूपाण्यगदाभ्यत्यन्तदंसनम् अम्लानमङ्गयाम्मालाशिरस्य विदापनम् अधजलजितस्य पङ्कजं चारुशोभनं हिमवान् वाहनं सिंहरत्नानि विधानि च यदावसून्यं तुरयापानपातबन्धनादिवः शेषश्च सर्वनागसमहामणिविभूषितं नागहारं ददस्य दत्ते पृथ्वीं अन्यैरपुतदैर्देवसुरैर्दे विभूषणैरायुधैस्थिता सम्मानेन राजोच्चसाटः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमा भूर्गन्नभवः अमायुधात् महतापरिषत् महानुभूत् चक्षुभुस्सकलालोकसमुद्राश्रिजगम्बरे चचालावगाजलसोकलाश्च महीधराः देवा स्वामदातामुजसिंहवाहिनीं तुष्टयोर्मनोष्टेन भक्तिनं नार्थमूर्तयः दृष्ट्वा समस्तभ्यन्तरैरत्वम्रारयः सन्नद्धाकिलसैन्यास्तमुत्तस्थितदायुधाः आक्यमेधक्रोधादाभाष्यमहिषासुरः अभ्यधावत तं शब्दामशेषैरवृतः सदर्शदेव्याप्तलोकत्रयेन्दुषा पादाक्रान्त्यानतभोगिरीडलिखिताम्बरं क्षोभितादेशपातालधनुर्जानुसुनामितं दिशाभिजतहस्रेण समव्याप्य संस्थितं नवं तथा प्रवृत्त युद्धदयादेव्यासरद्विषां शस्त्रास्त्रबहुलां तिरादेविदिगम्बरं महिषासुरसेनानि युक्षराक्षमहासुरः युयोधे चामरश्चान्योत्रङ्गबलमदः रथरामैदाषड्भिरदग्राक्रमहासुरः आयुध्यदायुधानाञ्जसहस्रेणमहाहनुः पञ्चाशद्भिश्चरीतरिसुलोमहासुरः आयुधानां सदेशद्बिर्बाक्षरविधेरणे गजवायुसहस्रो हिरण्यकप्रदारतः वृदारथानां कोट्या चोध्यस्मृद्ध्यता बिडालाक्षदानाञ्जमचद्भिरधायुधैः ईदेशस्तत्र रथानाञ्जरथानं परिवर्तः अन्यतत्र रथानागहैरवृताः ईदिवसं देव्यसः तत्रमहासुराः कोटिकोटिसहस्रैस्प्रधानां दन्तरान्धः हयानां च वृतयुद्धस्त्राभून्महिषासुरः रोमरैर्बिन्दुबाले सदत्ते मसलै सदा ईदिवसं देव्या खड्जै पुरुषभट्टसैः केचिच्चक्षुभिस्सिक्ते केचित्पादन्धवरे देवी खड्गप्रहारैः सतेताहन्तं प्रचक्रमः साधुस्तानि चण्डिका लीलयो प्रच्छेदस्रासर्वशिनि अनायस्ताननादेवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणिजेश्वरी सोऽपि क्रुद्धोदेव्यवाहनकेसरी चचारासुरसैन्येषु वनेषु वहतासनः निःश्वासाणं जया शैध्यमानारिणीम्बिका ओं तयैव सद्यः सम्भूता गणासहस्रतः युधिष्ठिरपरिषद्बिन्दुबालासुवट्टसैः नासेन्द्रगणान् देवीशक्तिप्रवहिताः अवादयन्तपठान् गणासिंहसदापरे
कृतङ्गाच्च तथैवान्यतस्मिन् युद्धमहोत्सवे ततो देवीलदृशूलेन गदया सत्यविष्टिभिः खड्गादिभिः सहितो निजगानमहासुरान् पातयामास एवान्यान् घण्टास्मनुर्मोहितान् वज्रान्भूर्वाचेन मध्वाचान्यनकर्षयत् केचिद्भिदाकृतास्तीक्ष्णे खड्गवादस्ताम्रे उभयतान् वादेन गदया सिद्धूसेरते एवश्च केचिद्रुद्रं मुसलेन संहताः केचन्नपतिता भूमो भिन्नासुरेण वक्षति निरन्तराश्च रौघेण कृत्वा चैत्रणाजिरे स्येनानकारिण प्राणान् मृगुचास्तिस्तार्तनाः येषान् जिद्बाहो चिन्नचिन्नगृहस्ताम्रे शिराजवेदरङ्गेशमन्यमध्यविदारिता उच्चतनङ्गा सोमरे वेतुर्या महासुराः एकबाह्वाक्षुजनकृताः चिन्ने विचार्ये सहसीरदावनरुत्थिता कबन्धायी देव्या गृहेदा प्रमायुधाः नन्दुष्टापरदत्रा युद्धदुर्गलया स्मृताः कबन्धाचलदर्शा खड्गशक्तिष्टवाणयाः तिष्ठतिष्ठभाजं देवी मन्ये महासुराः पादरायस्वरैश्वसन्धरा आगम्यसा भवत् तत्र प्रभुत् समहारण स्वर्णदत्तमहानद्यस्त्रपुरुषस्त्रवो मध्यजासरसैन्यसवर्णसर्वाजनं क्षणेन तन्महासैन्यमद्राणधामिगा विन्यक्षणदावन्यश्रणदारमहाजयं सिंह महाराजमृच्छजं हृदयसरः नरेभ्यो मरारीणां सूर्यो चिन्वति देव्या गणेशैस्तत्रामहेश्वरैः ऐधे शान्तुचोदेव पुष्पवृष्टिमुचादिवि ॐ देवमहात्मने द्वितीयः ओम ऋषुर्वाच निहं यमानं तत्सैन्यमवलोक्य महासुरः सेनानीक्षराको वाद्यायोद्धिपदाम्बिकां सदैवेन्द्रवर्षेण वर्षमरेतुरः यथा मेरुगिरेशृङ्गद्वयवर्षेण द्वयदः तस्य चित्वा ततो देवे लीलयवसरोत्तरा जघान्तरगान् बाणैर्यन्तारण्यवाजिनं शिक्षायुधनिस्सज्जध्वजन्ता समत्रितं व्याधाजैव गात्रे चन्द्रधन्वानवासिकैः सच्चन्नधन्वा गरुडो हतास्वहस्सारथिः अभ्यगातान् देवे खड्गजन्मधरोऽसुरः सिंहमाहत्य खड्गेन दक्षिणधारिणमूर्धनि आजगानभुजय सव्यदेवप्यतवेगवान् तस्याः खड्गमभिसम्प्राप्य कृपालनन्दन ततो जग्राह सोमसुखबोधनिर्लोचनः शिक्षभद्रकाल्यं महासुरः जाज्वल्यमानं तेजब्रह्मरात् दृष्ट्वा दक्षोलं देवी सोलमुञ्चदा अच्छोलदेन हस्तेन च महासुरः अते तस्मिन् महावीर्यमहेशमोपदौ आजगामगजारूढः चाम्रात्रिसार्धनः शोभजक्तुं मोजा देव्याश्रमं विवादृतम् ओङ्काराभिहतं पादयामास निष्प्रभां भग्नादित्यनिबधितां दृष्ट्वा क्रोधसमन्विताः चीक्षाभ्यामरसोलमरणसदाच्छिनतु तदस्महमुत्पत्त्यगजं माद्रस्थः बाहुयुद्धेन युधेन च धृतारिण युध्यमानो तदस्तस्मान्नान्महिङ्गदौ विविधाय संरब्धौ प्रहारे ददारणैः तदा वेगार्थमुत्पत्तिर्वच्चमृगारिण करप्रहारनिसरष्टामरसुकृतं हृदयग्रश्चरणे देव्या शिलावृक्षादिबृहतः नन्दं शूलैश्वकरालशुभागाः देवे कृद्धावधावधेतूर्णयमाचोद्धनं भास्करमिन्दुबालेन वर्णस्थान्तरधामृगम् उग्रासमुग्रवीर्यं तथैव महाहनं त्रिनेतराजत्रिशूलेन जघान परमेश्वरी बेडालस्यासनागाय पादयामास वैशिरः युद्धरदुर्मुखञ्जोभेदुरेर्निर्णयमक्षय एवं संक्षयमाणे दुःसंज्ञमहिषासुरः माहिषणस्वरूपेण त्रासयामासाङ्गणान् काञ्चित्तृणप्रहारेण अक्षरक्षभयस्तापरान् लाङ्गुलदाडिदाचान्यान् शृङ्गाभ्यां चुदारुदान् वेगेन दाञ्चित्तपरान्नादेन भ्रमणेन च निःस्वादनुभवनेनान्यर्पादयामास भूतले यवात्यप्रथमानेकमभ्यदासोदरः सिंहः हन्तु महादेव्या कोपञ्चक्रेदोऽम्बिका स्वभिगोपान् महावीर्याग्रक्षणमहीधराः गङ्गाभ्यमरुदान् चां शिक्षभजन्नान् च वेगभ्रमणविक्षन्ना महीधस्य व्यसीर्यता लाङ्गलेन हताश्चाब्दे प्लावयामास सर्वतः पुरतस्रङ्गः भिन्नश्च खण्डं खण्डविर्घनाः श्वासा निरासा सहसो निवेदनपदोगलाः विधिक्रोधमात्मातमापदन्तु महासुरं दृष्ट्वा दाचण्डिकाङ्गो बन्धत्वदायदागरोत् साक्षात्पादस्वैवासन्तबन्धमहेश्वरो हत्याजमाहिषणोपसोऽविबद्धो महामृधे ततसिंहभवस्य जियावतस्याम्बिकाद्रः क्षणतावत्प्रिया खड्गवाणिर्दृश्यता तत एवादपुरुषं देवी चिच्छसायिकैः खङ्खट्यजर्मणा सार्धं ततस्वभून्महागजः करेण च महासिंहं तञ्च कर्षयति च कर्षदस्तकरं देव खड्गेन निरकुरुन्दता ततो महासुरो भूयो माहिषमुपरास्तः तदैव क्षोभयामास त्रैलोक्यराजं तदग्रद्धा जन्मादिण्डिका भानुत्तमम् ओमनमनश्चैव जहासदनुल्लोचनः नरध्वजाद्रक्वभिपदैर्यमदत्तः षाणाभ्याञ्चिक्षेपनिण्डिका मृतभूतरां साजितां रहितास्तेन चूर्णेन दिशोरक्रैः वायुधं मदोद्धूतमुरायुगलाक्षणं भवन् देव्युवाच गर्जगर्जक्षणं मूढः मधुयावत्पिबाम्यः मया त्वयः दैत्रेव गर्जिष्यन्ति वासुदेवताः विष्णुवाच एवमुक्तसमुत्कृत्यदारूढः महासुरं पायनकं गण्डे जुगलय नमदाडयत् ततः स्वयमेवदाक्रान्तसयामघातः
अध्यष्टा एव सिद्धिव्यवी यमवर्धा अक्षष्टान् देवासोध्यमानो महासुरः तया महाजनादेवी अदृच्छत्वारिवादाः ततः सर्वं दैत्यदय नन्दनासदत् प्रहरञ्जपरञ्जग्म सकला देवतागणाः विष्णुसुन्दरादेव देवी महर्षिभिः जगद्वन्धरोदयनन्दश्रोगणाः ॐ देवमहात्म्ये तृतीयः ॐ ऋषिर्वाच ओं चक्रावय सुरगणारहवीर्य तस्मिन्द्रात्मनिष्ठार्बलयति देव्या तां दृष्टो प्रणतिनम्रसरोधारां सा वाग्भिप्रहर्षिपुलगोद्गमचारुदेहाः देव्या यया तदविदं जगदात्मदिक्कानिसेदेवगणतमोहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नदास्माविधासभानिदानः यस्या प्रभावमतुलं भगवानन्दो ब्रह्माहरस्य नहि उत्तमलं च सा चण्डिकाखिलजगत्परिपालनाय नासाय चाबुभस्य मयदिङ्गरोधु या श्री स्वयं भुवनेश्वरलक्ष्मी पापात्मना कृतयामृतयेषु बुद्धिः श्रद्धा साङ्गलजनप्रभमस्य लज्जातान्त्वानदास्माभिबालय देवी विश्वं किं वर्णयामदौरोम्यचिन्त्यमेतत् किञ्चाद्वीर्यमसरक्षयगारिभूरि किञ्चाहवेर्जरदानि तवाद्भुतानि सर्वेषु देव्यसृतवर्णादिकेषु हेतुस्तमस्तेदान् विगुणापदेशैर्यज्ञायसे हरिहरादिभिरप्यवार सर्वाश्रयामखिलमदेवभूता इन्द्रियाचितहि प्रमाप्रकृति सोमाद्या यस्यातमस्सृतातमदेरणेन तृप्तिं प्रयातमुखे देवी स्वाहा शिवै पितृगणस्य च तृप्तिः दुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिः द्रवचिन्त्य महाव्रताभ्यस्य देह नियते इन्द्रियतत्त्वसारैः मोक्षाद्यभिर्मुनिभिस्तस्तमस्तदोषैर्विद्या सा भगवती परमाहि देवी शब्दात्मिकासु मलज्जैषानुधानामुद्यधरं जपदपडावसाम्नां देवी त्रयी भगवती भवभावनाया वार्ता च सर्वदेवतां परमात्यहन्त्री मेधासि देवी यथिताग्रशास्त्रधारा दुर्गासुदुर्गभवदागरनवरसङ्गा श्रीकैटभप्रसयेत्प्रदाधिवासा गौरी त्वमेव सिद्धिमौलिकप्रतिष्ठा ईषत्सहसमूलं परिपूर्णचन्द्रबिम्बानुकारकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहरमात्रविषादधाति वक्त्रं विलोक्यता सा महिषासुरेण दृष्ट्वा तदेव दुर्दं भृगडीकरालामुच्च साङ्ख्यन्नः प्राणममुषामहर्षिस्तवदेवयत्रं चैद्यव्यतेः कृपदादर्शनेन देवी प्रसीद परमा भवति भवाय सत्यविनाशेत को भवति कलानि विज्ञातमेतदधनेव धस्तमेतान्यतं बलं शिवबलं स्वं महिषासुरस्य ते सम्मता जनपदेशधरानि तेषां तेषां यशांसि स च न च धीतिधर्मवर्गः धन्यासेव निभृदात्मोच्चतारा येषां तदभ्यदा भवति प्रसन्ना धर्म्याणि देव सकलानि कर्माणि नित्याकृतः प्रतिदिनं सुकृते करोति वर्गं प्रयाच तथा भवति प्रसादलोकत्रयदेवतेन दुर्गे स्मृता हर्तभेदमधेशन्तो स्वस्थे स्मृतामतिप्रयोजभाविदासि दारिद्र्यदिक्वायहानिगात्मधन्या सर्वभगायकरणाय यदार्थयुक्ता देवचेतवैतदेवन्दनामनरगायगिराय पापं सङ्ग्रामृत्यमधुरं यदेवं प्रयाधिमत्वेतनमहितान्वशंसि देवी वैवगन्न भवति प्रकृतोधस्मात् सर्वादुरादर्शप्रहिणोस्त्र लोकान् महेन्द्रभोहस्त्रभूता युक्तमधिर्भवति खड्गप्रभागरनगिरस्फुटगृहीतुराग्रगान्त्रिमहेन्द्र सत्रोचनानां यन्नागदावलयन्तमधिन्त्यकण्ठा योग्यान्नां तविलोक्यर्वृत्तवृत्तसमनं तवदेवयलरोपन्तदेवतैः वीर्यञ्चाशन्तदेव पराक्रमाण वैरीश्वरदेवतयात्मयर्थं केरोपमा भवते पराक्रमस्य रूपञ्चतत्रभैहारिपुत्रा चित्ते गुवातमदृष्टा त्वय्येव देवी वरदे भवने त्रयेऽपि त्रैलोक्यवेदकलां रूपनाशनेन त्रादात्मयन्तमूर्धरदे भत्वा देवतादिवरगुणभवप्यवास्तामस्माकं मधुमसुरार्भवं नमस्ते शूलेन पाहि नो देवी पाहि गत्येन च अम्बिके घण्टास्वरेण च पाहि चापजानुदिनेन च राज्यां रक्षप्रदीक्षा चण्डिके रक्षदक्षिणे रावणेनात्मशूलस्य अभ्रेश्वरी सौम्यानि या लोपानि त्रयोत्युचरन्ति यानि चात्यर्थघोराणि तैरक्षमासंस्थाभवन् खड्गज्वलगदावेन जास्राणि देम्बिके हरपल्लवशङ्केन नक्षत्रपतः ऋषिर्वाच एव सदादरैः दिव्यैकुसुमर्धनोद्भवैः अत्युदाजोदान्धः त्रिधा नाल्यवरैः भक्त्यादमस्कैः त्रैसैः दिव्यैरुभैः स्फुलिता राहप्रसादमुखे नमस्तान् मनदान्तरान् देव्युवाच वेदान्ध्रे सहस्रवेदस्मत्तोर्ध्वाञ्जितं देवावूचुः भगवत्यागनं सर्वनचिन्तनवदिष्यते यदयन्यः तस्माकं महिषासुरः यदि यापरदे स्वयास्माकं दुरे महेश्वरी संसृतानो कृतात्महिंसेदा परमापदः यश्चवत्यस्त्वयेद्यभिस्पाशन्त्योत्कमलायने दास्या वित्तत्योभये धरसम्पदं बुद्धे अस्मत् प्रसन्नात्मं भवेदः सर्वदाम्बिके ऋषिर्वाच इति प्रसादादेव देवदोऽध्यदात्मनः दधेत्युक्त्वा भद्रकाळि बहु दहितान्नुभ
नित्यदत्कयदम्भोपासम्भूतसायुधापरा देवी देवतरेभ्य जगत्प्रहितेषिणि पुनश्च गौरी देहात्सादमुद्भूतायुधाभूत् वधाय दुष्ट इत्यानतदा शम्भनशुम्भयोः रक्षणाय च लोकानदेवनमुपकारिणि दक्षिणशमयाख्यातं यथा कृतयामते ह्रीं ॐ हे श्रीमार्कण्डेयपुराणदेवमाहात्म्ये चतुर्थः ओम अस्य श्री उत्तमचरित्रस्य रुद्र ऋषिः महासरस्वती देवता ओम अनुष्ठुप्छन्दः भीमाशक्तिः भ्रामरी बीजम् ओम सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तमचरित्रपारायणे विनियोगः। ध्यानम् ओम घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायुधम् हस्ताब्जयदहदेङ्घनादव्रजक्षितासूर्यप्रभां गौरीदेहसमुद्भवान् जगतामाधारभूता महा पूर्वामत्र सरस्वतीमनभजे सम्भादिदैत्यार्दिनीम् ॐ क्लीं ऋषिर्वाच पुराशुम्भनिशुम्भाभ्यमसुराभ्यां श्रीपतेः त्रैलोक्ययज्ञभागाश्चाकृताभगवलाश्रयत् तावे अवसूर्यतान्नत्वधिकारं दधीन्दव कौमेरमधयाम्याञ्च चक्रादवृणस्य च अन्येषां दैवत्यामेव निर्धिं चक्रवर्णिकर्म च ततो देवाभिनद्धोता बृहष्टराज्ञापरागताः हृदाधिकाराः श्रेयसाभ्यां सर्वे देवन्राकृताः असुरा महासुराभ्यां तानेव नोत्तरस्थिपरायुधम् अयास्माकं मरोदत्वेधापस्मृताखिला भवतानादीक्षामदक्षिणात् परमापदः इति कृत्वा मदिन्देवा हितमां त्वनगेश्वर यज्ञसत्रदेव विष्णुमाय अमृतश्रुतः देवा ऊचुः नमो देव्ये महादेव्ये शिवाय सततं नमः नमः प्रकृत्यै भद्राय नेता प्रणदात्मदाम् रौद्राय नमो नित्याय गौर्यधात्रे नमो नमः ज्योत्स्नाय चन्द्ररूपिण्ये सुखाय सततं नमः कल्याण्ये प्रदामृत्यै सिद्ध्यै कुण्डै नमो नमः नैऋत्याम्बुभ्रयोलक्ष्मे सर्वाण्यै ते नमो नमः दुर्गाय दुर्गभाराय साराय सर्वकार्ण्ये ख्यात्यधय कृष्णाय धेम्राय सततं नमः अतिसौम्याय रौद्राय नदासस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूते विष्णुमायातिसद्विधा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षेत्रमित्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिर्वेणुस्थिते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चायरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षाद्रूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेणुस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेणुस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठा त्रिभूतानां जाग्रेषया भूतेषु तदन्तस्या व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णामेतद्व्याप्त्या योत् नमस्तस्यै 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 नमो नमः सदासुरैपूर्वभीष्टं त्रया तथासुरेन्द्रेण दिने देवता करो ददामदभेदरीश्वरि दोहारभद्राज्ञपद्यापदः यासां वरदाञ्जोद्धदैत्यस्माभिः या च स्मृतादिक्षणमेव हन्तिनः सर्वापदभक्तब्रह्ममूर्तिभिः ऋषिरुवाच एवं सवादियुक्तानां देवानां तत्र पार्वती स्नानोऽभ्यायोजाहमव्यानुपुरन्दर सा प्रवृत्ताभवद्भिस्तु यदेत्रग सहस्रेरेरगोसा तस्यास्त्यासमुद्भूताब्रवीच्छिव अत्र ममैति क्रियते शुम्भैर्चिराकृतिः देवे समेदे समरे सुशुम्भय नपरायुधैः नैरेरगोसा दत्तस्य पार्वत्य सुधाम्बिका कौशिकी समस्तेषु तदलोके सुगीयते अस्यामनिर्गदायां कृष्णाभूत्सा विपार्वती
कालिकेशमाख्याता हिमाचलकृताश्रया यदोमिकामनोभ्राण सुमनोहर ददारचण्ड मण्डश्चाभिरुत्यो ब्रह्मणुम्भयोः आभ्यागम्भाय चाख्यातदेव सुमनोहर काव्य श्रीमहाराज भासेन्दि हिमाचलो नैवदाद्रिक्वजद्रो दृष्टं जनितम न्यायदाङ्गाप्यो देवी गृह्यतां च सुरेश्वरा स्त्रीरत्नमजार्वागीर्योदन्दिधुस्तुषा साधु तिष्ठा दैत्येन्द्रादेहं भवान् द्रष्टुमर्हति यानि च रत्नानि प्रभो दैलोक्येनमस्तानि साम्प्रदामहन्ते गृहे ऐरासमानेतो गजरत्नं परन्दरात् कार्यान्तरिक्षैद्रवाहयः गवानहं संयुक्तमेतिष्ठगणे रत्नभितमहानेन यथासि प्रेसोद्धृतं नेद्रेशमहापद्मासमानितोधिनेश्वरात् किञ्जलिक्नीं तदाजाब्दिलमङ्गजं क्षत्रनिवारणङ्गे काञ्चनासरतिष्ठति धायापुरसीतायुधेः वृत्तरुक्रान्तामसत्कुर्यजात्वया हृदा पादसलराजस्य भ्रातुस्सपरिग्रहे निजम्भस्याब्धिजाताश्च समस्ता रत्नजातयः अग्निरभिभ्यमग्नसवासि केवलैक्यरत्ननमस्ताभ्यः श्रीरत्नमशा कल्याणी त्वया स्मानगृह्यते ऋषिर्वाच निशम्येद्वजस्सम्भागयोः प्रेषयामास ग्रीवं दैत्यमहासुरो प्रेषयामास ग्रीवं तं देव्यमहासुरो इति चेत् व्यक्तव्यासागत्वचनान् मम यदा योऽभ्यतं प्रीत्या सह कार्यं त्वया लघु सदत्र गत्वा यत्रास्तदैलद्यशोभने सा देवतां प्रदाप्राह लक्ष्मणभयाग्र दूत उवाच देवी दैत्यजरशुम्भदैलोक्य परमेश्वरः दूतोऽहं रजितास्तेन सह तमैगताः ॐ वत्सः अधमयातः अव्याहतज्ञत्रवादि यथा सदा देवयोनिषु यज्ञलाकलैत्यरसदाह्यदृणसुदुः मम त्रैलोक्यमिथुनमदेवशानुगाः यज्ञभागनहं सर्वभाषानुपस्मामुदसङ्कृतिः त्रैलोक्यं रत्नानमवस्यान्यशेषतः तह्यवरत्नं च हृत्वा देवैत्रवाहनं क्षीरोदमगनोद्भूतमश्वरत्वममामरैः निश्चयद्रवं संयज्ञत्पुरितं यान् देवेषु गन्धर्वेषु वर्गेषु रत्नभूतानि भूतानि दानमय्येव शोभने श्रीरत्नभूतान् त्वां देवी लोक्यमन्यमहवयो सा त्वमस्मानुभागच्छयत्नभुजो वयं मां वा मनुजमवापि श्रीशम्भविक्रमं भजत्वजं च राभागरत्नभूसाद्वयतः परमैश्वर्यप्रवृत्तमप्सदमत्परिग्रहात् एतद्भृतमालोचमत्परिग्रहदामृगः अशुर्वाच इत्युक्त्वा सदा देवी गम्भीरा सदाजो दुर्गाभूतभद्रा येदं दार्यते जगत् देवी उवाच सत्यवक्तदयानात्र मिथ्याचिन्तिद्वयोदं त्रैलोक्याधिपतिशुम्भनिशम्भश्चादिदादृशः किन्वत्रयप्रतिज्ञानं मिथ्यात्रयदैहं त्रयदामल्बुद्धित्वार्तिज्ञा यथा व्योमाञ्जय सङ्ग्रामे यमदृप्तविमोहति यमे प्रतिफललोकनमभक्तभूषति तदा गच्छद् शुम्भो महादरः माञ्जित्वा किञ्चनेनात्र पाणिगृह्णातु मे लघु दूतोवाच औलुप्तासमयवत्वं देवी ब्रूहिमागतः त्रैलोक्येकः पुमास्तिष्ठेदग्रे ब्रह्मणशुम्भयोः अन्येव दैत्यानां सर्वेदयवानवैविधि तिष्ठन्तं मुखे देवे किं पुनः स्त्रीत्वमेव गा इन्द्राजितकलादेवा सत्तुर्यशानसंयुगे शुम्भादीनां कथन्ते शास्त्रीप्रयासम्मुखो सा त्वं गच्छमयैव कवाशं शुम्भनिशुम्भयोः वेदाकर्षणैर्धोता गौरवामजोष्यति देव्युवाच एवमेव तत्परि शुम्भनिशुम्भश्चातिवीर्यवान् किङ्करो कृतज्ञानदानालोदाब्रा सत्त्वं गच्छमय यत्तन्ते यथा सर्वमादृतः तदा यत्त्वग्रहणायसयुक्तङ्ग्रहयुक्तं जय श्रीमार्कण्डपुराणे देवमाहात्म्ये पञ्चमः। ओं ऋषिर्वाच इत्यागर्णवजो देव्या सदोदमर्षमूलितः समाश्रितमागं यदैत्राजाय विस्तरात् तस्य तद्वाक्यमागन्यास्रातः सक्रादप्राहरित्यानमधिबन्धुः मृलोचनं होम हे धूम मृलोचनासुत्वं स्वदैन्यपरिवारितः कामानबलाद्दुष्टाङ्केतकर्षणविपुलां तत्परिप्राणः कश्चिद्यदिवो तिष्ठदेवरः सम्भ्रम्यवरोपेक्षगन्धर्व एव वा। ऋषिर्वाच तेनाज्ञप्तस्ततः शीघ्रं सदैत्यधूम्रलोचनः व्रतश्रेष्ठसहस्रेणामद्राणां तदृष्ट्वादां देवेन्दुहिनाजलमंसिदां जगादक्षेप्रयाहीतिमूलं मनुसम्भयोः न चेत् प्रीत्या च भवति मुद्भरत्यन्वेष्यति तदोबलान्नयां जगदग्निकुलां देव्युवाच दैत्यासुरेण बृहितः बलवान् बलमूर्धः बलायन समामेवं तं ततः किं ते ग्राम्यः ऋषिर्वाच इत्युक्तः स धावत्यमुद्रोचनः कर्णे दम्भस्मरचकं
कारणे दम्भस्मासाच्चकाराम्बिकाधः अधकृतं महादैन्यमद्राणन्धाम्बिका ओर्षायधासेष्णदक्तेशक्तिपरस्पतिः तददृढत्वभात्कृत्वानादासभैरवं कपासुरसेनाय सिंहदेव्या स्ववाहनः काञ्चित्करप्रहारेण दैत्यनास्येन चापरान् आक्रम्य हिरणान्यजगः महसरान् केषाञ्चित्पाडयामासनैकोष्ठानिकेसरी यदा प्रहारेण सरस कृतवान् मृदग ऋच्यन्नवाह शिरसः कृतासनधापरे कवचरुधिरङ्गोष्ठान्येषा हृदयस्रः क्षणेत्परं क्षैर्यं महात्मना तेन केचन देव्यावाहनेन अतिगोपिना श्रुत्वा देव्याहन्तं लोचनं बलाञ्चक्रुतङ्ग्रस्न देवे कृणादः जुगोपदैत्यादिशम्भप्रस्फुटदाधरः आज्ञायामाश्चतौ चण्डमुण्डो महाधुरौ हेजन हे मुण्डबहुभिर्वर्धौ तत्र गच्छ यत्वा समानितालघु केशश्वाकृष्वद्भावैधिवा संयुधि तथा देशविधः सर्वे दसरहितम् तस्याः हताय दुष्टाय सिंहे दुर्गादे शीघ्रामिकं मद्भागृत्वा रामधामिकां ॐ देवी महात्मे षष्ठः ओम ऋषुवाच आत्मवास्ततदैत्याचण्डमुण्डप्रगमाः शत्रङ्गबलभेदयुरभ्युदायुधः दरुस्थितदेवी मे श्रद्धा साङ्गे स्थितां सिंहस्य परशैलेन्द्रः शृङ्गे महतिकाञ्जने ते दृष्ट्वा तां समादतुद्यमं चक्रर्यताः अग्रष्टजापासराधरास्तथान्यसमयभगाः तदा कोपञ्चकारोच्चैरम्बिकान्दीन् प्रति कोपेन जास्यावदनमशेवर्णा बहु तदा प्रौढेगुळात्तस्य अल्लाडवर्गादृतो कालीकरालवदनानुष्क्रान्तासुभासिनी यत्कट्वाङ्गरा नरमालयभूषण देवीपी जन्मपरिधाना दुष्कमांसादिभैरवा आदिविस्तारवदना जिह्वालनभीषणा निमग्नरक्तनेन नादापुरमुखा सापेगेनभिभजिता वघातेन्द्य महादुरात् सैन्यतत्रविरारेणामभक्षयतद्बलो वाग्निग्राहप्रग्राहि योधघण्टसमन्वितान् तदे समादायैकहस्तेन मुखे चिक्षुवारिणान् तथैव योधं तुरगे रथं रथिनाथः निक्षेप्यवक्रे दर्शनैस्तरुन्त्यतिभैरवो एकञ्चग्रह ग्रीवाय सहजापरं राजेनक्रम्य युवान्यामरस्यानुपवधेतु कार्मुकानि शस्त्राणि महास्त्राणधाद्रैः मुखेन जग्राह वृषाधिधान्यपि बलेनानुत्पलं सर्वमद्राणान्तरात्मनो ममर्दाभक्षयाचान्यादृढयात्तदः अजेन युधा केचित् केचित् खट्वागिदाडितः जग्मुर्विनाशमस्रादन्ताग्रहव्यस्तदा क्षणेनात्मलं सर्वमस्राणादिवादितं दृष्ट्वा चण्डाभिताङ्गारवतिभीषणं सरवर्षभीमाक्षिन्ता महाग्रह छादामचक्रैश्चाचण्डमुण्डक्षिप्तसहस्रतः कानि चक्राञ्जनेकानि विषमाधर्मसो बभुर्यत्कम्बानि सुमहानिमहोदरं तदोजहस्रशाभिम्भैरवनादिनी कालीकरालवक्त्रान्तादर्शनजपिलाः उत्थाजमहासिंहं देवी मुण्डदा गृहीत्वा यासयदे ज्योतिरस्य जनासनाचनद अधमुण्डाभ्यदावतं दृष्ट्वा चण्डनुबाधितं ममप्यवादायद्भूमो साखड्गदाः हतदेशान्तसैन्यां दृष्ट्वा चण्डनुबाधितं मुण्डं जतमहावीर्यं जतभेजभयादनं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाटः सामित्रोऽभ्यचण्डिका मया तव बहुतो चण्डमुण्डो महावसो इत्यज्ञानमयं मनिसम्भजनेष्यसि ऋषिरुवाच एवं तावारिदोष्टमुण्डमहादुरो उवादिकालीं कल्याणि ललितानि निगमवचः यस्मात् चण्डं मुण्डीं च गृहीत्वा उपागता कामिणोके ख्यातादेव भविष्यति। ॐ देवमहात्मने सत्तमः।
ओम ऋषुर्वाच चण्डाग्ने दैत्यमुण्डे मृवादिते बहरे च सैन्येषु क्षैरे सुरेन्द्रेश्वर ओम दधकोपराधीन चेतः सुमहप्रदावान् उद्योग सर्वसैन्यानां दैत्यानामादेशः आद्य सर्वबलैर्दैत्याः षडधिरायुधः अम्बुनां च दुरासीत् प्रबलैर्वृताः कोटिवीर्याणि पञ्चासहस्राणाङ्कुलानि वै शतङ्कुलानि धूम्रेण निर्गच्छन् धूमाज्ञया कालकार्दोहृतामौर्य कालके सदासुराः युद्धाय सज्जा निर्यान्तो आज्ञा त्वरिता मम इत्याज्ञाप्यासनपतिः शुम्भैरवसाधनः निर्जगामः सैन्यसहस्रैर्बहुभिर्वदः अयताञ्चण्डिका दृष्ट्वा सैन्यमधिवेशनं जातुनैपोर्यामास धरणी गगनादन नरसिंहनाद भगवान् रूपा घण्टाध्वनेन दन्नादम्बिका चोमप्रभुयत् धनुर्व्याजमः घण्टाननादपुरङ्गिमुखः नैर्भिष्णैकालिदिग्यं स्तारदार्ना तन्निनादपसृत्य दैत्यदैन्यसं देवी सदा काले सर्वव्यपरिवारिताः एतस्मनन्तरे भूपाविनाशाय दुरद्विषान् भवायमनसिंहानामतिवीर्यबलान्विताः ब्रह्मेन्द्रः विष्णुनाथेन्द्रस्यक्तयः शरीरेभ्यः निष्क्रम्य उग्रवा चण्डिकायोः यस्य देवस्य यज्ञोपदः पुष्णवाहनो तद्वदेवस्य दश्चक्रान् मुद्रं हंसक्रदाक्षमण्डलो आयातमणादित्य ब्रह्माणि साधीयते माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाबलया प्राप्त चंद्ररेखा विभूषण कौमारीदत्तहस्ता च मयूरप्रवाहन योजोऽभ्यायो दैत्यनम्बिकाङ्गरूपिणी तथैव वैष्णवीरुशक्ति गरुडोपरिदंस्थिता शङ्खचक्रगदाशार्लखड्गहस्ताभ्युपायो यज्ञवाराहमतनरूपया विप्रदो हरेः शक्तिदाप्यायो तत्र वाराहिं बिभ्रतीन्द्रं नारदिंहेन सिंहस्य बिभ्रतीर्सम्भवः प्राप्ता तत्र क्षिप्रक्षत्रक्षत्रहतिः वज्रहस्ता तथैवेन्द्रियगजराजोपरिस्थिता प्राप्ता सहस्रनयनायुधादग्रस्तदैव सा तदा परिवृतास्ताभिरीशानवदेवशक्तिभिः अन्यन्तामद्राजे घृमोप्रत्याह चण्डिकां तदो देवी तिरेरात्विनिष्ठादादिभिष्णा चण्डिकादित्यरत्युत्तासुवादतन्नादिनी सा च धूम्रजटिलाम् ईशानपुराजित दोदत्वङ्गच्च भगवान् पार्श्वशम्भनुशम्भयोः ब्रूहिशम्भनुशम्भञ्चादान् दानवावधिगर्वतो एचान्यवासत्रायुद्धाय नोपस्थितो त्रैलोक्यमिन्द्रलभतान् देवासिन्धुर्भुजः यूयं प्रयातमाता यदि जीवितोच्छदा बलाबले वा धवदा चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छतु मृत्युन्तमक्षे यतोऽनेको दौत्येन दया देव्या शिवस्वयं शिवदूते लोकेऽस्मिंस्ततः साक्षात्मागता तेऽपि धृत्वा वचोदेव्यसराख्याता महारुद्रः अमर्षापूर्दाजग्मुयत्रयात्यायनिस्सदा तदा प्रथमेवाग्रे सरसत्यष्टुभिः वर्षरुद्धता अमर्षस्तां देवी मुरारयः ॐ साचतान् बृहदान् बाणजयवदित्यपरस्वधान् ॐ द्विचैलयात्मादाधरं मुक्तैर्महेश्भिः तस्याकृतस्तदा काळिसोलवादादारदान् खट्वागवयदां चारीन् कुर्वती वितरत्तदा कमण्डजलक्षेपहतिवीर्यान् सह ब्रह्माणि जागरक्षत्रेण तस्मधावति माहेश्वरी त्रिशूलेन धाचक्रेण वैष्णवी दैत्याधिकार कौमारिधादित्यादिगोपन ऐन्द्रियकुलशवादेन तदसौ दैत्यदानवाः वेदुर्विधारुधिरवरुषिणः चण्डप्रहार उद्ध्वस्तनुषाग्रक्षतपदसः वाराहमूर्त्या नबन्धश्चक्रेण च विराजिता खैरे नखैर्विधारदाश्चान्यान् भक्षयन्ति महाद्रान् नारदिंहेश्वराराजो नादपूर्णादिगम्बरा चण्डाट्टहासुरहितरासोत्यादिभीषिता वेदपृथिव्यां मदिनास्तांशगता इति मातॄणां गृभ्यमध्यन्तमहाद्रान् दृष्ट्वाभ्युवायुर्विधैर्देवानिकाः बलयनवरान् दृष्ट्वा दैत्यान् मातॄणार्गान् वेदोऽभ्यायो गृध्वरक्तविजो महाद्रः प्राक्तविन्दर्यदाभोमोस्यतिरेरतः समत्वादिमेधिन्यादत्प्राणवृदात्रः वेदेशगदावणित्य तदचैन्द्रियस्वज्रेण रक्तभिगमणायतु कुलजनः दास्यादुभस्रावदोणदं समत्तहस्त्रवादपराक्रमः यावत् दातस्यतिरेरात्रक्तबिन्दवः तावन्तपुरुषाजाताद्वीर्यबलाक्रमः भवन्तेजाव्यस्तत्रापरुषा रक्तम्भवः सममातृभिर्यत्युग्रासहस्रपादादिभीषो पुनश्च वज्रवादेन क्षमतमस्यद्रोहिता प्रवाहरक्तरुद्रस्त्रधा सदा यादहस्रधा वैष्णविदमरेकेनाञ्चक्रेणाभिजग्राहणः
तदयादाडयामास ऐन्द्रियरुद्रेश्वरो वैष्णवचक्रभिन्नशिरुद्रविष्णुं भवि सहस्रव्याप्तप्राणे सहस्रज्रा सत्याघन कौमारी वराहि चतुरासना माहेश्वरी त्रिशूलेन कृविजं महासुरौ सजाभिगदयादैत्यातर्वयवाहनदप्रसगु मातृकोपदमाविष्टवरतु यमहाग्रह तस्याह तस्य बहुधा सत्तुलादिभिर्भुवि भवादय वै रक्तो घ्यसेनासुरः तैष्ठाद्रस्रगम्भूतैर्श्रै सकलं जगत् व्याप्तमासीत्तदेवाभयामा जगमुत्तमो कामिषण्णान्द्रान् दृष्ट्वा चण्डिकां प्राहसत्वर उवाचकारीं चामुण्डै विस्तीर्णवदनं गुरु नक्षस्रवा सम्भूतनक्तविन्दुर्महाद्रा रक्तविन्दव्रजेत्वत्वं वक्रेण विनवेगिना भाक्षादेवरेण नमहाद्रान् एवमेषक्षयन्दैत्यक्षणक्तविंशति भाक्षाणास्त्वया च ग्राह च तत्यंसिजापरे इत्युक्त्वार्धो देवी सूर्येण अभिजगानदं विख्यानकाले विग्रहे रक्तबीजस्योणितं ततो जगानधागतया त्रीणिकां नजास्य वेदनाञ्चक्रेगतपादं विल्पिकामपि तस्याः तस्य देहः तुरुः श्रावणोणितं ततस्तत्त्रेण चामुण्डं प्रतीक्षति मुखे समुद्राये स्यात्तपादं महासुरा तांशकाः राजामुण्डमोणितं देवेश्वरेण वज्रेण चामुण्डेन निदृष्टभिः जगानक्तबीजं तामुण्डं जगानक्तबीजं तं चामुण्डवेशोणितं सौवादं हैपृष्ठ्यजस्रतङ्घः वीरक्तशमहैवालक्तबीजमहासुरः ततस्ते हर्षमुद्रा महाविश्रेरुपा येषां मातृणाय तनुर्भवता देव महात्मये ओम राजोवाच विजयत्रयमाख्यातं भगवान् भवतां मम देव्याचरितमाहात्म्यं रक्तबीजोदादितं भूयश्चैम्याहं श्रोतो रक्तबीजनिवादिते चकाशुम्भकर्मानुशुम्भश्चातिको पुनः ऋषिरुवाच चजारगो मदनं रक्तबीजनिवादिते शुम्भासुरनिशुम्भश्चाहवे न हन्यमानं महासैन्यविराट्यामक्षमुद्वहान् अभ्यवासुम्भदामक्षासेनया तस्याग्रतस्तदा पृष्ठे पार्वयमादरा सन्दर्शिष्टकृता युद्धो हंतो देवोपायुः आजगा महावीर्य शंभ्य गोब्रैर्वदाः निहान्तञ्चण्डिकां गोपात् कृत्वा युद्धमातृभिः तदा युद्धमदेवासीत् सरवर्षमदेवोग्रं मेघयोर्वर्षद चिच्छस्ताभ्यां चण्डिकां सुसरोत्तरैः ताडयामासाङ्गेषु सुरेश्वर शस्त्रविहेरसुरेश्वर विशम्भनुषदं खड्गं जन्मजाताय सुप्रभा आदाळयन्मूर्तिसिंहं देव्यवाहनमुत्तमं काळदेवाहने देवेक्षरप्रेणासिमुत्तमं निजुम्भस्याश्चर्मच्चाष्टचन्द्रकं छिन्ने जन्मन् खड्गे जासिक्तं क्षरः कामप्यस्वचक्रे चक्रेण अवगागतं गोपात्मातो शुम्भोदासोलचक्राहदानवः आयदामुष्टपातेन आदिव्यचौर्यानिद आदिव्याधिगतांसविजिक्षां प्रति सा देव्या त्रिशूलेन भिन्नाभस्वप्नमागता तदा परिशास्त्रमायां दैत्यमङ्गो आहत्यादेव बाणोभेरभूतले तस्मिन्नवतो भो मनुशुम्भोभेमक्रमे भ्रातरेदेव संक्रुद्धः प्रयो हन्तुमण्डयां सरधस्तदात्युच्चैर्गृहेदा प्रमायुधैः भजैरष्टाभिरुतलैवार्व्याप्य तेषां बहो नभः अमयान्तमालोक्य देवीन गमवादयतु व्यासेभ्यञ्जाभिश्चकारादुसः पूरयामच रघुवंशघण्टासुनेनः नमस्तदैत्यज्ञानतेजोधिदायिन तदस्मः महानादै स्याजिते पूरयामद्गगनङ्गान्तदे दिशोदशा तदा कालिकमत्पत्यगन क्षामदारयतु कराभ्यान्तर्निनादेन काक्मनस्तेतिरारः अट्टाटः सुमध्वदुसोदुतिकारः तैस्सर्गादरसरसृङ्गव्राव्यो दुरात्मांस्तिष्ठे व्याजाहाराम्बिकायदा तथा येत्यभिहतं देवैरागासंस्थैः शुम्भेनागत्यासित्यं
ज्वालातिभीष्णा अयातमन्यकूटाभासान्निरस्नामहाविदया सिंहनादेन सिंहस्याव्याप्तं लोकत्रयान्तरं यद्घातनस्वनो घोरो आनवरेवदो सम्भोक्तान्द्रान् देवे सम्भस्तप्रहितान् दुरान् चिक्षस्वसहस्रतः तदा सा चण्डिका क्रुद्धा सूर्येनाभिजगानदं सतदाभिहतो भूमौ मोक्षितो निपायितः ततो शम्भसम्प्राप्त्या चेतनामत्तकार्मुकः आजगांसरे देवीं कालीङ्गे श्रीनाथः पुनश्च कृत्वा बाहो नामयुतां गुणजस्वरः चक्रायुधेन दीर्घाष्टादया श्रेणुचण्डिकां तदा भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी शिक्षायदानि चक्राणि स्वसरैः सायुष्याञ्चतान् ततो निशुम्भः वेगेन कथमादाय चण्डिकाम् अभ्यावतमयहन्तं दैत्यानाथमहावृता तस्या भवदेव दुर्गदानुच्छयचण्डिका खड्गेन धारेण ततो लङ्कमादते सोलहस्तमायां धनुषम्भवराब्दनं पृथिव्या सूर्येण वेगाविद्येन चण्डिका भिन्नसदस्सूर्येण हृदयान्मृतवरः महाबलो महावीर्यस्तिष्ठेति प्रचोदन् तस्य निष्क्राम्य देवी बृहस्य वदनः विराच्युच्यते खड्गेन ततो सा भुवि ततः सिंहराजोग्रहं दंष्ट्राक्षुण्णग्रधरान् अद्रांस्तांकाली सौदूतिधापरान् कौमार्युक्तिनिर्भिन्ना केचिन्नेस्मृहासुराः ब्रह्माण्डमन्त्रभूतेन अथोयेन निराकृताः महेश्वरी त्रिशूलेन भिन्नाभिस्तापरे वाराहितुण्डघातेन केशूर्णीकृता भुवि खण्डं खण्डं चक्रेण वैष्णव्यानार्वाकृतः वज्रेण चैन्द्रियहस्ताग्रहमुक्तनुधापरे केचिद्विनेसुरसुराः केचिन्नष्टामः हवात् भक्षदासापरे काले शिवदूते मृगादिवै ॐ देवमहात्मने नमः। ॐ ऋषुर्वाच विशुम्भनिहतं दृष्ट्वा भ्रातरं बाणदमतं हन्यमानं बलं देवा शुम्भं ब्रवीद्वचः बलावले पादिष्टत्वं बलावले पादिष्टे त्वं मा दुर्गे गर्ववापः अनास्यं बलमाश्रित्य युध्यते यातमान्ये देव्युवाच एके वाहं जगत्यत्र द्वितीया कामवापरा अस्यैतादुष्टमय्येव वसन्त्यमद्विभूतया ततः समस्ताः सदेव्यो ब्रह्माणि प्रमुखालयं अस्या देव्यासनो जग्मुर्गे रेकेवासीत् पुराम्बिका देव्युवाच अहं विभूत्या बहुभिर्यथा स्थिता तत्समृतं मया एवादिष्टं याज्ञस्रो भव ऋषुर्वाच ततः प्रवृत्तदेव्युत्थं देव्या सम्भस्योभयो अस्य तान्तर्वदेवानामसराणां च दारुणं सरवर्षैस्तैजस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्योद्धव्यात् सर्वलोकभयङ्करं दिव्यान्यस्त्राणि सहस्रमुचैर्यान्यधाम्बिका बभञ्जदान् दैत्येन्द्रास्तस्त्रभिः घातुकर्तृभिः मुक्तानि यस्त्राणि दिव्यान् परमेश्वरी बभञ्जले एवोग्राहङ्काराभिरोचदानिभिः तदसरदेवी माचरसुरः सावित्रिदा देवी धनुश्चैर्यभिः छिन्ने धनुर्दैत्येन्द्रस्तथा शक्तिमुदाधे चिच्छदेवी चक्रेण तामप्यसगरे सुधां ततः खड्गमुपादाय सतचन्द्रं च भानुमतु अभ्यदावत्तदा देवीं दैत्यानामधिपेश्वरः तस्यावदेवासुं खड्गञ्चिच्चण्डिका धनुर्मुक्तैर्बाणैश्चर्मचा कमलालं हता स्वददा दैत्या चन्नधन्वा सारथि व्यग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्चदावदस्यमुद्गरं निस्तैत्रैः तथा विसभ्यदावत्तमुष्टमुद्यं वेगवान् समष्टिं पातयामास हृदय दैत्यपुङ्गवः देव्यास्ताञ्चाभिसा देवी कलेनो रस्य ताडयतु कलप्रहाराभिहतो निपातमहीतले दैत्यराजा सहसा पुनरेव स्वत्तः उत्पत्य च प्रगृह्योच्चै देवी नमास्थितः तत्राभिसा निराधारायुधे तेन चण्डिका निरुद्धं खेतदा दैत्यचण्डिका जपरस्परं चक्रप्रथमं सिद्धमनिविस्मयकारकं तदा नियुद्धं दुर्जरं कृत्वा तेनामृतः उत्पाद्य भ्रामयामादिचिक्षधरणीदले साक्षात्वधरणीं प्राप्य मुष्टिमध्यं वेगतः अभ्यादावदष्टात्मा चण्डिका निधनेच्छया तमायान्तं देवी सरदैत्येनेश्वरं जगत्यां पातयामास अभित्वा सूर्येणोक्षति सगता सुभवदौर्यं देवेश्वराग्रक्षतः कालया सकलामृद्भ्यं साक्षिद्वीपां समर्पणं ततः प्रसन्नमखिलमहते तस्मिन्द्रात्मनि जगत्स्वास्थ्यमधिवाप निर्मलं चानुभः उत्पादमेघादुल्काय प्रागादस्थमयोः सरदामार्गवाहि
तरिदमागवाहिन्यस्तन्धस्तथा संस्तत्तरबाधिते तदेव गणासर्वे हर्षन् भरमानसाः अभोर्नहृदयतस्मिन्गन्धर्वालिन्दानिगुः अवादयासु देवान्यनन्दश्चाप्सरागणाः अवपुण्यसदावादासुभ्रमभूतिवागरः यद्वरष्टाग्नयसान्तासान्तादिचनितस्वनाः ओं देवः मेदशमः ओं ऋषिरुवाच देव्याहते तत्र महासुरेन्द्रे देन्द्रावन्यपुरोगमस्तात् कात्यायनीं दुष्टपुरुषकलाभात् विकासोत्तराभ्युगासदासाः देवी प्रसन्नात्यहरे प्रसेद प्रसेद मातर्जगदहगिलस्य प्रसेद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी धराचरस्य आधारभूता जगतस्त्वमेकमहीश्वरी विनेतस्थितासि अवान्वरोपस्थिताय त्वयेतदाप्यते कृष्णमलङ्गवीर्ये त्वं वैष्णवीदक्तिरनन्दवीर्या विश्वस्य बीजब्रह्मसिमाय सम्मोहितान्देवतमस्तमैज त्वं वै प्रसन्नभो मुक्तिहेतुः विद्यातमस्तास्तव देवी वेधा स्त्रियातमस्ता सकलाजगत्सु त्वयैकया पूरितमम्बये तत्काते स्त्रीस्तव्यपराप्रवृत्तिः सर्वभूताय रादेवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता एका वा भवन्तप्रमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदयस्थिते स्वर्गापर्गदे देवी नारायणि नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्यवरदोषक्ते नारायणि नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सृष्टिस्थितिविनाशानशक्तिभूते जनार्दने गुणाश्रये प्रणमये नारायणि नमोस्तुते शरणागतदीनात्तापरित्राणपरायणे सर्वस्यातिहरे देवी नारायणि नमोस्तुते हंसयुक्तमानस्ते ब्रह्माणि रूपधारिणि कौसां भक्षरिके देवी नारायणि नमोस्तुते विशोलचन्द्राहिधरे महावृषभवाहिनि महेश्वरी स्वरूपेण नारायणि नमोस्तुते मयूरकुक्कुटवृते महायुक्तिधरोनघे कौमारयोरगुस्थाने नारायणि नमोस्तुते शङ्खचक्रगदाशार्ङ्गगृहेत प्रमायुधे प्रसेद वैष्णवरूपे नारायणि नमोस्तुते गृहेतोग्रमहाचक्रे दंष्ट्रोद्धृतमसुन्धरे वराहरूपिणि शिवे नारायणि नमोस्तुते नृतहरूपिणे अग्रेहं तु दैत्यानुकृतोद्यमे त्रैलोक्यत्राणदहिते नारायणि नमोस्तुते किरीटिमहावज्रदहस्नैनोद्बले वृत्रप्राणहरे चेन्द्रिय नारायणि नमोस्तुते श्रोदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोस्तुते दंशाग्रालवदने शिरोमालाविभूषणे चामुण्डमुण्डमधुरे नारायणि नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिसुधे द्रुवे महारात्रि महाविद्ये नारायणि नमोस्तुते मेधे सरस्वती वरे भूतिबाधविदामसि नीदे त्वं प्रसीदेसे नारायणि नमोस्तुते सर्वस्वरूपे सर्वे सर्वसमन्विते भयभ्यस्त्राहिणो देवी दिव्ये देवी नमोस्तुते एतत्यवदनं सौम्यलोचनत्रयभूषितं पातुरस्त्रभीतिभ्यः कात्यायनि नमोस्तुते ज्वालाग्रालमत्युग्रा मदेशादुरदोनो त्रिशूलम्बादुनोद्भिर्भद्रकाळी नमोस्तुते हिनस्दैत्यदेजासि स्वदेन्य स्वनेन पुर्या जगत् साघण्डपदनुभूति साघण्टापातनो देवी पापेभ्यो न सुतानि वा असुरासुरग्वपङ्कशरदस्ते ग्रोज्वलः शुभाय खड्गो भवतु चण्डिके त्वानता वयं रोगानशेषानभंसि दुष्टारुष्टादिकामान् सकलानभिर्कान् त्वामाश्रितानान्नराणां त्वामाश्रिताश्रयितां प्रयान्ति एतत्कृतं यत्कथनं त्वया च धर्मद्विषां देवि महासुराणां रूपैरनैकैर्बहुदात्ममूर्तिं कृत्वा मिकेतत्प्रकरोति काम्या विद्येशास्त्रे विवेकदीपेष्वाद्ययुवाक्षे च वाक्ये च गात्वदन्या मम त्वगर्तेति महान्धकारे विभ्रामयत्येतवदेव विश्वं रक्षांसि यत्यग्रविशाश्चनागायत्र्यारयोदस्य बलानि यत्र दावानयत्र ददाब्धिमध्ये तत्र सदा त्वं परिभासि विश्वं विश्वेश्वरी त्वं परिभासि विश्वं विश्वात्मदाधारयसीति विश्वं विश्वे तवन्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्रा देवी प्रसीद परिपालयनोभिनीते नित्यं यथासुर वदादधुनैव सज्जः पापान् सर्वजगदामृतमन्नयासु उत्पादपाकजनिताश्च महोपसर्गान् प्रदानां प्रसीदत्वं देवी विश्वात्यहरिणि त्रैलोक्यवासनामिज्ये लोकानां वरदाभ देव्युवाच वरदाहं सुरगणा वरं यस्मन्नदेक्षत
अमृणध्वं प्रयच्छामि जगदामुपकारकं देव ऊचुः सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनं देव्युवाच वैवस्वतेन्द्रे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्य उत्पत्स्येते महाद्रो नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्थो नाशयिष्यामि विन्ध्याचलनिवासिनि पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रयुक्तास्तु दानवान् भक्षयन्त्यास्तदानुग्रान् वैप्रयुक्तान् महासुरान् रक्तदन्ता भविष्यन्ति दाडिमे कुसुमोपः ततो मां देवता स्वर्गे मत्स्यलोके च मानवा स्तुवन्तो व्याहरिष्यन्ति तदुदं रक्तदन्तिकां भूयश्च ततवार्षिक्या मनावृष्ट्याम्यभंसि मनोवृष्ट्यामनम्भसि मुनिभिः संस्थिता भूमौ सम्भविष्याम्य योनिज ततस्य तेन नेत्राणा निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्त्यमनुजा सदाक्षीमेति मां ततोऽहमखिलं लोकमात्मदयः समुद्भवैः हरिष्यामि सुरासाकैरावृष्टे प्राणधारकैः शाकाम्बरीति विख्यातं तदा यस्याम्यहं भुवि तत्रैव च वरिष्यामि दुर्गमाख्यां महासुरं दुर्गादेवीति विख्यातं तन्मे राम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षिष्यामि मुनीनां त्राणकारणात् तदा मां नयः सर्वे स्तोष्यन्त्यानन्दमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति उदाहरणाख्यत्रैलोक्ये महाबाधाञ्जलिष्यति तदाहं भ्रामरं रूपं कृत्वा क्षयशत्पदं त्रैलोक्यसहितार्थाय वदिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा स्तोष्यन्त्य सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा व्यतीर्याहं करिष्यामि निसंशयम् ॐ जय श्री मार्कण्डेयपुराणे देवी महात्म्ये एकादशः। ओं देव्युवाच येभिस्तवेश्च मान्नित्यो स्तोष्यते यः समाहितः तस्याहं सकलां बाधान् नाशयिष्यामि असंशयं मदगैढवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तत्त्वत्पदं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम् शत्रुदो न भयन्तस्यादस्यतो वानरयुताः न शास्त्रनवतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोत्रव्यं च तदा भक्त्यं परस्वस्त्ययनं हि तत् उपदर्गानदेशास्तु महामार्यसमुद्भवान् तथा त्रिविधमुत्पादं माहात्म्यं संयमयेन्मम यत्रैतत्पठ्यते सम्यक् सदा नादत्विमोक्षावे सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमाचार्यं द्राव्यमेव च जानता वापि बलिपूजा तथा कृतं प्रदिच्छिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यान्ममैतन्माहात्म्यं कृत्वा भक्तिसमन्वितः सर्वबाधाविनिर्मुक्तधनधान्यसदान्वितः मनुष्यमत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयत्शुभः पराक्रमं च युद्धे जयाय निर्भयपुमान् रपः संशयन्ति कल्याणं विद्यते नन्दते जगुलं पुंसां माहात्म्यं वृणयेन्मम शान्तिकर्माणि सर्वत्र स्वप्नदर्शने ग्रहपीडास्तोग्रासो माहात्म्यं वृणयान् मम उपदर्गतमय्यान्ते ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नृभिर्दुष्टं सुस्वप्नोपजायते बालग्रहविभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानामदेशानां बलहानिकरं वरं रक्षोभूतमिदाचारं पठनादेवनाशनं
सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्चागन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैर्प्रोक्षणैर्यैर्हनस्मृतम् अन्यैश्चैर्भोगे प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृतुश्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनः कीर्तनं मम विद्येश्वरतो यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् धृते वैरिकृतं भयं पुंसा न जायते युष्माभिस्ते याश्च ब्रह्मर्षिभिः ब्रह्मणाश्च कृतस्तासु प्रयच्छद्युषुभां मतिम् अरण्ये प्रान्तरे वा वेदावाग्निपरिवारितः दस्युभिर्वा ऊर्ध्वशून्यगृहतो वा विषकृभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राजा वृद्धेन चाज्ञप्तो वद्यो बन्धगतो विवा आघान्वितो वा वातेन स्थितो होते महार्णवे तत्सुजाभिशस्त्रेषु सङ्ग्रामे वृषदारणे सर्वबाधासु घोरासु वेदनाभ्यर्थितो विवा स्मरन् ममैदच्छरितं नरो मुच्चेदसङ्कटत् मम प्रभावा सिंहाद्यादस्य वा वैरिणस्तथा विवरदेवा प्रयन्ते दरितस्फुरितं मम ऋषिरुवाच युक्त्वा सा भगवती चण्डिका चण्डविक्रमा अस्य तामेव देवानां तत्रैवान् दर्धीयता तेऽपि देवानिरन्दकाः स्वाधिकारान् निधापुर यज्ञभागवजः सर्वे चक्रविन्निहेतारया दैत्या सदेव्या निहते शुम्भे देवरिपोविधि जगद्विध्वंसने तस्मिन् महाग्रहविक्रमे शुम्भे च महावीर्यदेशाः एवं भगवती देवी सानित्या पुनः पुनः सम्भोयुगुरुदेवोपाजगतः परिपालनम् अयेन तन्मोह्यते विश्वं सैव विश्वं प्रसूयते सायायिता च विज्ञानं तुष्टा बुद्धिं प्रयच्छति व्याप्यन्त्रये तत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्य महाकाले महामारी स्वरूपया शैवकाले महामारी शैवदृष्टिर्भवत्यजा स्थितिं करोति भूतानां शैवकाले सनातने भवकाले नृणां लक्ष्मीवृद्धिप्रदा गृहे शैवाभावे तदा लक्ष्मीर्विनाशायोपजायते स्तुता सम्भविता पुष्पैर्गोपगन्धादिभिस्तदा ददादिवृत्तं मुद्रा शमतिघर्मे गतिर्शुभा ॐ देवी श्रीमार्कण्डेयपुराणे देवमहात्म्ये द्वादशः। ओं बालार्कमण्डलभासां चतुर्बाहुं त्रिलोचनं पासं घोषवराभीतिर्धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत्ते कथितं भूमदेवी माहात्म्यमुत्तमम् एवं प्रभावसा देवी येदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपै महाराज शरणं परमेश्वरीम् आराधिता दैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इदस्य वचः श्रुत्वा श्रद्धस्य नराधिपः प्रणिपत्य महाभागं तं ऋषिं संसदव्रतं निर्विण्णोतमत्वेन राज्यापहरणेन च जगामदध्यस्तपदे स च वैश्यो महामुने सन्दर्शनार्थमुम्बाय नदीवृन्निसंस्थितः स च वैश्यस्तपस्ते देवीषु त्वम्बरञ्जपन् तौ तस्मिन् पुल्ले देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणं च कृतस्तस्या पुष्पधूपाग्निदर्पणैः निराहारो यताहारो तन्मनस्को समाहितो ददतुस्तो परिञ्चेव निजगात्रादृदक्षिणम् एवं समाराधयतो स्त्रिभिर्वर्षैर्यतात्मनोः परिदुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूपा त्वया च कुलनन्दन ततस्तत्प्राप्यतां सर्वं परितुष्टादामि तत्। मार्कण्डेय उवाच ततो वव्रेवृको राज्यमभिभ्रंस्यञ्जन्मनि अत्रैव च निरन्दाजोहस्यत्वं बलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वग्रे निर्भिन्नमानसः रमेत्याहमिति प्राज्ञा सङ्गमिच्छुतिकारकम्। देव्युवाच
स्वल्पैरहोभिर्नृपदे स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपोनस्खलितं तव तत्र भविष्यति मृतश्च भूय सम्प्राप्य जन्मदेवाद्यो स्वतः सावर्णिको नाम मनुर्भुवन् भविष्यति वैश्यवर्यत्वया यश्चावरस्मत्वभिवाञ्छितः सम्प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाविलचिदम्बरं बभूवान्धरिता सद्यो भक्त्यातामभ्यस्थिताः एवं देव्यावरल्लद्वादशः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः एवं देव्यावरल्लद्वादशः क्षत्रियर्षभः सूर्याजन्मसमासाद्य सावर्णिर्भविता मनुः क्लीं ओम हे श्री मार्कंडेय पुराण देवी महात्म्ये त्रयोदशः नमो देव्यै महादेव्यै शिवाय सततं नमः नमः प्रकृत्यै भद्रायै शिवाय सदा सदाम् सप्तदि पाठान् नारायणेन भगवान् श्रीरत्नेदमस्तु स्वस्ति प्रजाभ्यो प्रपालयन्तां न्यायेन मह्यं महिषाः गोब्राह्मणेभ्यः स्वमस्तमित्यं लोकाः समस्ताः सुखिनो भवन्तु न्यायेन वाचा परसेन्द्रियर्वाक्चात्मस्वभावात् करोमि यज्ञ सकलं परस्मै नारायणाय समर्पयामि श्रीमन्नारायणाय समर्पयामि यत्करोन्तु अपराधमस्मरणं क्रियते समयदमस्व नमस्ते प्रभवे